असुरानजयन्तदप्रतिरधस्याप्रतिरधत्वं यदप्रतिरधं द्वितीयो होतान्वाह प्रत्येव तेन यजमानो भ्रातृव्याञ्जयत्यधो अनभिजितमेवाभिजयति दशर्चं भवति दशाक्षर विराड्विराजेमौ लोकौ विधृता वनयोर्लोकयोर्विधृत्या अधो दशा अक्षर विराडन्नं विराड्विराज्येवान्नाद्ये प्रतितिष्ठत्यसदि भवा अन्तरिक्षमन्तरि क्षमिवाग्निध्रमाग्निध्रे। ॐ नमो भगवते रुद्राय आशुशिशानो प्रतिरधं कवचाय हुम्।